श्री आदित्य द्वादश नाम स्तोत्रम्। आदित्यः प्रथमं नामं, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं तु प्रभाकरः, पंचमं तु सहस्रांशुः, षष्ठं चैव त्रिलोचनः, सप्तमं हरिदस्वश्च, अष्टमं तु विभावसुः, नवमं दिनकरत् प्रोक्तं, दशमं द्वादशात्मकः, एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च। द्वादशादित्यनामानि प्रातःकाले पठेन्नरः, दुःखस्वप्नो नश्यते तस्य, सर्वदुःखं च नश्यति। ददृक्कुष्ठहरं चैव दारिद्र्यं हरते ध्रुवं, सर्वतीर्थकरं चैव सर्वकामफलप्रदम्। यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः, सौख्यमायुस्तथारोग्यं लभते मोक्षमेव च। आदित्यः प्रथमं नामं, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं तु प्रभाकरः, पंचमं तु सहस्रांशुः, षष्ठं चैव त्रिलोचनः, सप्तमं हरिदस्वश्च, अष्टमं तु विभावसुः, नवमं दिनकरत् प्रोक्तं, दशमं द्वादशात्मकः, एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च। द्वादशादित्यनामानि प्रातःकाले पठेन्नरः, दुःखस्वप्नो नश्यते तस्य, सर्वदुःखं च नश्यति। ददृक्कुष्ठहरं चैव दारिद्र्यं हरते ध्रुवं, सर्वतीर्थकरं चैव सर्वकामफलप्रदम्। यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः, सौख्यमायुस्तथारोग्यं लभते मोक्षमेव च। आदित्यः प्रथमं नामं, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं तु प्रभाकरः, पंचमं तु सहस्रांशुः, षष्ठं चैव त्रिलोचनः, सप्तमं हरिदस्वश्च, अष्टमं तु विभावसुः, नवमं दिनकरत् प्रोक्तं, दशमं द्वादशात्मकः, एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च। द्वादशादित्यनामानि प्रातःकाले पठेन्नरः, दुःखस्वप्नो नश्यते तस्य, सर्वदुःखं च नश्यति। ददृक्कुष्ठहरं चैव दारिद्र्यं हरते ध्रुवं, सर्वतीर्थकरं चैव सर्वकामफलप्रदम्। यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः, सौख्यमायुस्तथारोग्यं लभते मोक्षमेव च। आदित्यः प्रथमं नामं, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं तु प्रभाकरः, पंचमं तु सहस्रांशुः, षष्ठं चैव त्रिलोचनः, सप्तमं हरिदस्वश्च, अष्टमं तु विभावसुः, नवमं दिनकरत् प्रोक्तं, दशमं द्वादशात्मकः, एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च। द्वादशादित्यनामानि प्रातःकाले पठेन्नरः, दुःखस्वप्नो नश्यते तस्य, सर्वदुःखं च नश्यति। ददृक्कुष्ठहरं चैव दारिद्र्यं हरते ध्रुवं, सर्वतीर्थकरं चैव सर्वकामफलप्रदम्। यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः, सौख्यमायुस्तथारोग्यं लभते मोक्षमेव च। आदित्यः प्रथमं नामं, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं तु प्रभाकरः, पंचमं तु सहस्रांशुः, षष्ठं चैव त्रिलोचनः, सप्तमं हरिदस्वश्च, अष्टमं तु विभावसुः, नवमं दिनकरत् प्रोक्तं, दशमं द्वादशात्मकः, एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च। द्वादशादित्यनामानि प्रातःकाले पठेन्नरः, दुःखस्वप्नो नश्यते तस्य, सर्वदुःखं च नश्यति। ददृक्कुष्ठहरं चैव दारिद्र्यं हरते ध्रुवं, सर्वतीर्थकरं चैव सर्वकामफलप्रदम्। यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः, सौख्यमायुस्तथारोग्यं लभते मोक्षमेव च। आदित्यः प्रथमं नामं, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं तु प्रभाकरः,
पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदस्वश्च अष्टमं तु विभावसुः नवमं दिनकरत् प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःखस्वप्नो नश्यते तस्य सर्वदुःखं च नश्यति ददृक्कुष्ठहरं चैव दारिद्र्यं हरते ध्रुवं सर्वतीर्थकरं चैव सर्वकामफलप्रदम् यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः सौख्यमायुस्तथारोग्यं लभते मोक्षमेव च आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदस्वश्च अष्टमं तु विभावसुः नवमं दिनकरत् प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःखस्वप्नो नश्यते तस्य सर्वदुःखं च नश्यति ददृक्कुष्ठहरं चैव दारिद्र्यं हरते ध्रुवं सर्वतीर्थकरं चैव सर्वकामफलप्रदम् यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः सौख्यमायुस्तथारोग्यं लभते मोक्षमेव च आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदस्वश्च अष्टमं तु विभावसुः नवमं दिनकरत् प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःखस्वप्नो नश्यते तस्य सर्वदुःखं च नश्यति ददृक्कुष्ठहरं चैव दारिद्र्यं हरते ध्रुवं सर्वतीर्थकरं चैव सर्वकामफलप्रदम् यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः सौख्यमायुस्तथारोग्यं लभते मोक्षमेव च आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदस्वश्च अष्टमं तु विभावसुः नवमं दिनकरत् प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःखस्वप्नो नश्यते तस्य सर्वदुःखं च नश्यति ददृक्कुष्ठहरं चैव दारिद्र्यं हरते ध्रुवं सर्वतीर्थकरं चैव सर्वकामफलप्रदम् यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः सौख्यमायुस्तथारोग्यं लभते मोक्षमेव च आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदस्वश्च अष्टमं तु विभावसुः नवमं दिनकरत् प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःखस्वप्नो नश्यते तस्य सर्वदुःखं च नश्यति ददृक्कुष्ठहरं चैव दारिद्र्यं हरते ध्रुवं सर्वतीर्थकरं चैव सर्वकामफलप्रदम् यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः सौख्यमायुस्तथारोग्यं लभते मोक्षमेव च आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदस्वश्च अष्टमं तु विभावसुः नवमं दिनकरत् प्रोक्तं दशमं द्वादशात्मकः
एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःखस्वप्नो नश्यते तस्य सर्वदुःखं च नश्यति ददृक्कुष्ठहरं चैव दारिद्र्यं हरते ध्रुवं सर्वतीर्थकरं चैव सर्वकामफलप्रदम् यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः सौख्यमायुस्तथारोग्यं लभते मोक्षमेव च आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदस्वश्च अष्टमं तु विभावसुः नवमं दिनकरत् प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःखस्वप्नो नश्यते तस्य सर्वदुःखं च नश्यति ददृक्कुष्ठहरं चैव दारिद्र्यं हरते ध्रुवं सर्वतीर्थकरं चैव सर्वकामफलप्रदम् यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः सौख्यमायुस्तथारोग्यं लभते मोक्षमेव च आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदस्वश्च अष्टमं तु विभावसुः नवमं दिनकरत् प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःखस्वप्नो नश्यते तस्य सर्वदुःखं च नश्यति ददृक्कुष्ठहरं चैव दारिद्र्यं हरते ध्रुवं सर्वतीर्थकरं चैव सर्वकामफलप्रदम् यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः सौख्यमायुस्तथारोग्यं लभते मोक्षमेव च आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदस्वश्च अष्टमं तु विभावसुः नवमं दिनकरत् प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःखस्वप्नो नश्यते तस्य सर्वदुःखं च नश्यति ददृक्कुष्ठहरं चैव दारिद्र्यं हरते ध्रुवं सर्वतीर्थकरं चैव सर्वकामफलप्रदम् यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः सौख्यमायुस्तथारोग्यं लभते मोक्षमेव च आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदस्वश्च अष्टमं तु विभावसुः नवमं दिनकरत् प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःखस्वप्नो नश्यते तस्य सर्वदुःखं च नश्यति ददृक्कुष्ठहरं चैव दारिद्र्यं हरते ध्रुवं सर्वतीर्थकरं चैव सर्वकामफलप्रदम् यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः सौख्यमायुस्तथारोग्यं लभते मोक्षमेव च आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदस्वश्च अष्टमं तु विभावसुः नवमं दिनकरत् प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः
दुःखस्वप्नो नश्यते तस्य सर्वदुःखं च नश्यति ददृक्कुष्ठहरं चैव दारिद्र्यं हरते ध्रुवं सर्वतीर्थकरं चैव सर्वकामफलप्रदम् यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः सौख्यमायुस्तथारोग्यं लभते मोक्षमेव च। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदस्वश्च अष्टमं तु विभावसुः नवमं दिनकरत् प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःखस्वप्नो नश्यते तस्य सर्वदुःखं च नश्यति ददृक्कुष्ठहरं चैव दारिद्र्यं हरते ध्रुवं सर्वतीर्थकरं चैव सर्वकामफलप्रदम् यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः सौख्यमायुस्तथारोग्यं लभते मोक्षमेव च। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदस्वश्च अष्टमं तु विभावसुः नवमं दिनकरत् प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःखस्वप्नो नश्यते तस्य सर्वदुःखं च नश्यति ददृक्कुष्ठहरं चैव दारिद्र्यं हरते ध्रुवं सर्वतीर्थकरं चैव सर्वकामफलप्रदम् यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः सौख्यमायुस्तथारोग्यं लभते मोक्षमेव च। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदस्वश्च अष्टमं तु विभावसुः नवमं दिनकरत् प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःखस्वप्नो नश्यते तस्य सर्वदुःखं च नश्यति ददृक्कुष्ठहरं चैव दारिद्र्यं हरते ध्रुवं सर्वतीर्थकरं चैव सर्वकामफलप्रदम् यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः सौख्यमायुस्तथारोग्यं लभते मोक्षमेव च। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदस्वश्च अष्टमं तु विभावसुः नवमं दिनकरत् प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःखस्वप्नो नश्यते तस्य सर्वदुःखं च नश्यति ददृक्कुष्ठहरं चैव दारिद्र्यं हरते ध्रुवं सर्वतीर्थकरं चैव सर्वकामफलप्रदम् यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः सौख्यमायुस्तथारोग्यं लभते मोक्षमेव च। आदित्यः प्रथमं नामं द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशुः षष्ठं चैव त्रिलोचनः सप्तमं हरिदस्वश्च अष्टमं तु विभावसुः नवमं दिनकरत् प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःखस्वप्नो नश्यते तस्य सर्वदुःखं च नश्यति ददृक्कुष्ठहरं चैव दारिद्र्यं हरते ध्रुवं सर्वतीर्थकरं चैव सर्वकामफलप्रदम्
यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः सौख्यमायुस्तथारोग्यं लभते मोक्षमेव च। इति श्री आदित्यद्वादशनाम स्तोत्रम् श्री सूर्यार्पणमस्तु। ओम श्री सूर्यदेवाय नमः।